श्रीमद्भागवत नवमस्कंध अथ पञ्चदशोऽध्यायः। श्रीशुक उवाच, ऐलस्य चोर्वशीगर्भात् षडासन्नात्मजा नृप आयुःश्रुतायुः सत्यायुरयोऽथ विजयो जयः। श्रुतायोर्वसुमान्पुत्रः सत्यायोश्च श्रुतञ्जयः। रयस्य सुत एकश्च जयस्य तनयो मितः। भीमस्तु विजयस्याथ काञ्चनो होत्रकस्ततः। तस्य जह्नुः सुतो गङ्गां गण्डूषीकृत्ययोऽपिबत्। जह्नोस्तु पूरुस्तत्पुत्रो बलाकश्चात्मजोजकः। ततः कुशः कुशस्यापि कुशाम्बुस्तनयो वसुः। कुशनाभश्च चत्वारो गाधिरासीत् कुशाम्बुजः। तस्य सत्यवतीं कन्या मृची को याच तद्विजः। वरं विसदृशं मत्वा गाधिर्भार्गवमब्रवीत्। एकतः श्यामकर्णानां हयानां चन्द्रवर्चसां सहस्रं दीयतां शुल्कं कन्यायाः कुशिका वयम्। इत्युक्तस्तन्मतं ज्ञात्वा गतः स वरुणान्तिकम्। आनीय दत्त्वा तानश्वानुपयेमे वराननां। स ऋषिः प्रार्थितः पत्न्या श्वश्र्वा चापत्यकाम्यया। श्रपयित्वोभयैर्मन्त्रैश्चरुं स्नातुं गतो मुनिः। तावत् सत्यवती मात्रा स्वचरुं याचिता सती। श्रेष्ठं मत्वा तया यच्छन्मात्रे मातुरदत् स्वयं। तद्विज्ञाय मुनिः प्राह पत्नीं कष्टमकारषिः। घोरो दण्डधरः पुत्रो भ्राता ते ब्रह्मवित्तमः। प्रसादितः सत्यवत्यामैवं भूदिति भार्गवः। अथ तर्हि भवेत् पौत्रो जमदग्निस्ततोऽभवत्। सा चाभूत् सुमहापुण्या कौशिकी लोकपावनी। रेणुःसुतां रेणुकां वै जमदग्निरुवाहयां। तस्यां वै भार्गवऋषेः सुता वसुमदादयः। यवीयाञ्जज्ञ एतेषां राम इत्यभिविश्रुतः। यमाहुर्वासुदेवांशं हैहयानां कुलान्तकम्। त्रिःसप्तकृत्वो य इमां चक्रे निक्षत्रियां महीं। दुष्टं क्षत्रं भुवो भारमब्रह्मण्यमनीनशत्। रजस्तमोवृतमहन् फल्गुन्यपि कृतंहसि। राजोवाच, किन्तदंहो भगवतो राजन्यैरजितात्मभिः। कृतं येन कुलं नष्टं क्षत्रियाणामभीक्ष्णशः। श्रीशुक उवाच, हैहयानामधिपतिरर्जुनक्षत्रियर्षभः। दत्तन्नारायणस्यांशमाराध्य परिकर्मभिः। बाहून् दशशतं लेभे दुर्धर्षत्वमरातिषु। अव्याहतेन्द्रियौजः श्रीतेजोवीर्ययशोबलम्। योगेश्वरत्वमैश्वर्यं गुणा यत्राणि मादयः। चचाराव्याहतगतिर्लोकेषु पवनो यथा। स्थिरत्नैरावृतः क्रीडन् रेवाम्भसि मदोत्कटः। वैजयन्तीं स्रजं बिभ्रद् रुरोध सरितं भुजैः। विप्लावितं स्वशिबिरं प्रतिस्रोतः सरिज्जलैः। नामृष्यत् तस्य तद्वीर्यं वीरमानी दशाननः। गृहीतो लीलया स्त्रीणां समक्षं कृतकिल्बिषः। माहिष्मत्यां सन्निरुद्धो मुक्तो येन कपिर्यथा। स एकदा तु मृगयां विचरन् विपिने वने। यदृच्छया श्रमपदं जमदग्नेरुपाविशत्। तस्मै स नरदेवाय मुनिरर्हणमाहरत्। ससैन्यामात्यवाहाय हविष्मत्या तपोधनः। सवीरस्तत्र तद्दृष्ट्वा आत्मैश्वर्यातिशायनं। तन्नाद्रियताग्निहोत्र्यां साभिलाषः स हैहयः। हविर्धानीं मृषेर्दर्पान्नरान् हर्तुमचोदयत्। ते च माहिष्मतिं निन्युः सवत्सां क्रन्दतीं बलात्। अथ राजनि निर्याते राम आश्रम आगतः। श्रुत्वा तत्तस्य दौरात्म्यं चुक्रोधाहीरिवाहतः। घोरमादाय परशुं सतूणं चर्म कार्मुकम्। अन्वधावत दुर्धर्षो मृगेन्द्र इव यूथपम्। तमापतन्तं भृगुवर्यमोजसा धनुर्धरं बाणपरश्वधायुधम्। ऐणेयचरमाम्बरमर्कधामभिर्युतं जटाभिर्ददृशे पुरीं विशन्। अचोदयद्धस्तिरथाश्वपत्य
शक्तिभिर्गदासिबाणर्ष्टिशतघ्निशक्तिभिः अक्षौहिणिः सप्तदशातिभीषणास्ताराम एको भगवान् सूदयत् यतो यतोऽसौ प्रहरत् परश्वधो मनो निलौजाः परचक्रसूदनः ततस्ततश्छिन्नभुजोरुकन्धरा निपेतुरुर्व्यां हतसूतवाहनः दृष्ट्वा स्वसैन्यं रुधिरौघकर्दमे रणाजिरे रामकुठारसायकैः विवृक्णचर्मध्वजचापविग्रहं निपातितं हैहय आपतदृशा अथार्जुनः पञ्चशतेषु बाहुभिर्धनुष्यु बाणान् युगपत् ससन्दधे रामाय रामोऽस्त्रभृतां समग्रणीस्तान्येकधन्वेषुभिराच्छिनत् समम् पुनः स्वहस्तैरचलान् मृधिङ्घ्रिपानुत्क्षिप्य वेगादभिधावतो युधि भुजान् कुठारेण कठोरनेमिना चिच्छेद रामः प्रसभं त्वहेरिव कृत्तबाहोः शिरस्तस्य गिरेः शृङ्गमिवाहरत् हते पितरि तत्पुत्रा अयुतं दुद्रुवुर्भयात् अग्निहोत्रीमुपावर्त्य सवत्सां परवीरः समुपेत्याश्रमं पित्रे परिक्लिष्टां समर्पयत् स्वकर्म तत्कृतं रामः पित्रे भ्रातृभ्य एव च वर्णयामास तच्छ्रुत्वा जमदग्निरभाषत राम राम महाबाहो भवान् पापमकारषीत् अवधिन्नरदेवं यत् सर्वदेवमयं वृथा वयं हि ब्राह्मणास्तात क्षमयार्हणतां गतः यया लोकगुरुर्देवः पारमेष्ठ्यमगात् पदम् क्षमया रोचते लक्ष्मीर्ब्राह्मी सौरी यथा प्रभा क्षमिणामाशु भगवांस्तुष्यते हरिरीश्वरः राज्ञो मूर्धाभिषिक्तस्य वधो ब्रह्मवधात् गुरुः तीर्थसंसेवया चांहो जह्यङ्गाच्युतचेतनः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां नवमस्कन्धे पञ्चदशोऽध्यायः श्रीकृष्णार्पणमस्तु।